श्रीशैलेशदयापात्रम् श्रीशैलेशदयापात्रम् धीभक्त्यादिगुणार्णवम् यतीन्द्रप्रवणो वन्दे यतीन्द्रप्रवर्णं वन्दे रम्यजामातरं मुनिं रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्परा वन्दे गुरुपरम्परा यो नित्यमच्युत पदाम्बुज युग्मरुग्म यो नित्यमच्युत पदाम्बुज युग्मरुक्म व्यामोहत स्तदितराणि तृणाय मेने व्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य शरणं प्रपद्ये रामानुजस्य चरणौ शरणं प्रपद्ये मातापिता युवतयस्तनया विभूतिः मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य न कुलपतेर्वकुलाभिरामम् आद्यस्य नः कुलपतेर्वकुलाभिरामम् श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना भूतं सरश्च महदाह्वय भट्टनाथ भूतं सरश्च महदाह्वय भट्टनाथ
भट्टनाथ श्रीभक्तिसार कुलशेखर योगिवाहान् श्रीभक्तिसार कुलशेखर योगिवाहन् भक्ताङ्घ्रिरेणु परकाल यतीन्द्रमिश्रान् भक्ताङ्घ्रिरेणु परकाल यतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम्